यस्यां हि व्याप्यते रामकथा कीर्तनजोध्वनिः तस्यै श्रीमदयोध्यायै नित्यं भूयात् सुमङ्गलम् श्रीरामजन्मभूमिर्या महावैभवभूषिता तस्यै श्रीमदयोध्यायै नित्यं भूयात् सुमङ्गलम् या युक्ता ब्रह्मधर्मज्ञैर्भक्तैश्च कर्मवेत्तृभिः तस्यै श्रीमदयोध्यायै नित्यं भूयात् सुमङ्गलम् या देवमन्दिरैर्दिव्या तोरणध्वजसंयुता तस्यै यस्यां हि व्याप्यते रामकथा कीर्तनजोध्वनिः तस्यै श्रीमदयोध्यायै नित्यं भूयात् सुमङ्गलम् श्रीरामजन्मभूमिर्या महावैभवभूषिता तस्यै श्रीमदयोध्यायै नित्यं भूयात् सुमङ्गलम् या युक्ता ब्रह्मधर्मज्ञैर्भक्तैश्च कर्मवेत्तृभिः तस्यै श्रीमदयोध्यायै नित्यं भूयात् सुमङ्गलम् या देवमन्दिरैर्दिव्या तोरणध्वजसंयुता तस्यै यस्यां हि व्याप्यते रामकथा कीर्तनजोध्वनिः तस्यै श्रीमदयोध्यायै नित्यं भूयात् सुमङ्गलम् श्रीरामजन्मभूमिर्या महावैभवभूषिता तस्यै श्रीमदयोध्यायै नित्यं भूयात् सुमङ्गलम् या युक्ता ब्रह्मधर्मज्ञैर्भक्तैश्च कर्मवेत्तृभिः तस्यै श्रीमदयोध्यायै नित्यं भूयात् सुमङ्गलम् या देवमन्दिरैर्दिव्या तोरणध्वजसंयुता तस्यै यस्यां हि व्याप्यते रामकथा कीर्तनजोध्वनिः तस्यै श्रीमदयोध्यायै नित्यं भूयात् सुमङ्गलम् श्रीरामजन्मभूमिर्या महावैभवभूषिता तस्यै श्रीमदयोध्यायै नित्यं भूयात् सुमङ्गलम् या युक्ता ब्रह्मधर्मज्ञैर्भक्तैश्च कर्मवेत्तृभिः तस्यै श्रीमदयोध्यायै नित्यं भूयात् सुमङ्गलम् या देवमन्दिरैर्दिव्या तोरणध्वजसंयुता तस्यै यस्यां हि व्याप्यते रामकथा कीर्तनजोध्वनिः तस्यै श्रीमदयोध्यायै नित्यं भूयात् सुमङ्गलम् श्रीरामजन्मभूमिर्या महावैभवभूषिता तस्यै श्रीमदयोध्यायै नित्यं भूयात् सुमङ्गलम् या युक्ता ब्रह्मधर्मज्ञैर्भक्तैश्च कर्मवेत्तृभिः तस्यै श्रीमदयोध्यायै नित्यं भूयात् सुमङ्गलम् या देवमन्दिरैर्दिव्या तोरणध्वजसंयुता तस्यै यस्यां हि व्याप्यते रामकथा कीर्तनजोध्वनिः